चर्गणो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्ष फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशेतानि नामानि यपठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते अभीप्सितार्थसिद्ध्यर्थं पूजितो यशुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः सजीवरन्धराभ्यां नमः अरुन्धदेशिष्ठाभ्यां नमः श्रीसीतारामचन्द्राभ्यो नमः श्री अलवेलमङ्गापद्मावती समेत वेङ्कटेश्वरस्वामी देवताभ्यो नमो नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः आचम्य प्राणानायम्य गोविंदाय नमः विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं हृषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं संकृष्णाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अथोक्षजाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राहर्ये श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तु कुदृजाचायते भूमिभारकाः एतेषां विरोधेन पूजा कर्म समारभे पृथिव्याः मेरो पृष्ठदिशः कूर्मो देवता सुकलं छन्दः आसने विनियोगः अनन्तासनाय नमः प्रणवस्य परब्रह्मर्षि परमात्मा देवता दैवी गायत्री छन्दप्राणायामे विनियोगः ॐ भूः ॐ भोः ॐ स्वः ॐ महः जनः अन्तपः ॐ आपो ज्योतिरसमृतं ब्रह्मभोर्भवस्वरम् शुभाभ्यां शुभे शोभने मङ्गले मुहूर्ते अत्र पृथिव्यां शाल्मलिद्वीपे बृहदारण्ये भरतखण्डस्य पश्चिमदिग्भागे ऐरोपाखण्डे नेदरलैण्ड्स् देशे आयस्कार् नगरे श्री अलवेलमङ्गा पद्मावती समेत वेङ्कटेश्वरस्वामी देवता सन्निधौ समस्तदेवता ब्राह्मण हरिहर सन्निधौ अद्य क्रोधिनाम संवत्सरे उत्तरायणे वसन्त ऋतौ चैत्रमासे कृष्णपक्षे अद्यतिथौ द्वादश्यां वासरस्तु वासरः स्थिरवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे मंगलविशेषणविशिष्टायां शुभतिथौ शीघ्रमेव नूतनालय योग्यता सिद्ध्यर्थं यथाशक्ति अर्चन पूजां करिष्ये anyone wants to perform the archana? Yeah, if you want to perform archana, I will recite your gotra namas and you will be able to do the flowers and chant. See that? ध्यानम् अंगकलगणात् देवता पूजां करिष्ये कलशसंख्या विष्णुकण्ठे रसमाश्रितः मूले तत्रसुतो ब्रह्मा मध्ये मातृगणासुताः वृक्षवसागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो अथ यजुर्वेदः सामवेदोऽध्यथर्वणः अङ्गैः च सहिता सर्वे कलशामुपमाश्रिता अत्र गायत्री सावित्री सरस्वती शान्तिः पुष्टिकरे तथा आयान्तु देवपूजार्थं द्वितक्षयकारकाः गंगे च यमुने च गोदावरी सरस्वती नर्मदे सिन्धु कावेरी अस्मिन् जले सन्निधिं कुरु कलशगन्धपुष्पाक्षतैरभ्यर्चा कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं जलेन सम्प्रोक्ष्य तथा च महागणाधिपदेवता पूजां करिष्ये ध्यानं शुक्लां वरदं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तेषु अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयमाचमनीयं समर्पयामि उपचारिकस्नानम् अपोहिष्टामया भूतानौ जयदातनामहेरणाय चक्षुर्यो वशिवतमोरसस्तस्य भाजयते नः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मधाको जनसाचनः श्रीमहागणाधिपतये नमो नमः उपचारिकस्नानं समर्पयामि तथा शुद्धोदकस्नानम् ओम लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यं लतं लक्ष्मी सत्यं लक्ष्मी एव त्वं माम् अववक्तारं श्रोतारं दातारं धातारं अवानुचानमवशिष्यमवश्चाता आदौ व्रस्ता आदवोत्तराता आदौ दक्षिणाता आदौ चौर्भाता आदौ
अवाधरातात् सर्वतमा पाहि पाहि समन्तात् त्वं वाङ्मयस्तञ्चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादिदेयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं तयि लयमेष्यति सर्वं जगदिदं तयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसुतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमाः त्वं ब्रह्मभूद्भुवस्सुवरो गणादिं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारपरतरः अर्थेन्द्रशतं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारपूर्वरूपमकार मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्यागणकर्षिः नचोद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं ददन्तोर्मस्यैर्विघ्नानं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासुकं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं चतुष्टयादो प्रकृते पुरुषात् परम् एवं ध्यायत्यो नित्यं स योगी योगिनां परः नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः श्रीमहागणाधिपतये नमो नमः शुद्धोदकस्नानं समर्पयामि गन्धान् धारयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमविलेपनं समर्पयामि बुकादिपरिमलपटवासद्रव्याणि समर्पयामि नानाविधपरिमलपत्रपुष्पाणि समर्पयामि ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णिकाय नमः ओं लम्बोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं धूमकेतवे नमः ओं गणाध्यक्षाय नमः ओं बालचन्द्राय नमः ओं वक्रतुण्डाय नमः ओं ज्योत्स्नाय नमः ओं हेरम्बाय नमः ओं स्कन्दपूर्वजाय नमः ओं कुमारगुरवे नमः ओं सर्वसिद्धिप्रदायकाय नमो नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि धूमाग्रापयामि दीपद्रश्ययामि धूपदीपान्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यम् नैवेद्यं शतसोवेदं फलरड्डकृतं मृतं भक्षभोज्यसमायुक्तं गृह्यताञ्च गणाधिपा महागणाधिपतये नमो नमः कदली सद्यस्काल कदलीफलनैवेद्यं निवेदयामि मध्ये मध्ये पानीं समर्पयामि पुरापुष्णं तरापुष्णं हस्तपुष्पाणं पादपुष्पाणं समर्पयामि करावद्वर्तनं समर्पयामि पूगीफलैः सकर्पूरैर्नागवल्लीदलैर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यताम् श्रीमन्महागणाधिपतये नमो नमः सुवर्णपुष्पस्य दक्षिणां समर्पयामि मङ्गलनीराजनदीपम् कर्पूरघोरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि महागणाधिपतये नमो नमः कर्पूरदिव्यमङ्गलनीराजनदीपं सन्दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् श्रीमन्त्रपुष्पाञ्जलिं समर्पयामि ईशानसर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्म
शिवो मे अस्तु सदा शिवोमिति नमस्कारान् समर्पयामि अनेन कृत यथाशक्तिपूजनेन भगवन्तरात्मकः धर्मं श्रीविघ्नेश्वरस्वामी देवता चरणारविन्दार्पणमस्तु तथा श्री अलवेल मंगा पद्मावती समेत वेंकटेश्वर स्वामिनः भवानी शंकर स्वामिनः यथाशक्ति षोडशोपचार पूजां करिष्ये ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां वन्दे शम्भुमावतीं चरगुरुं वन्दे जगत्कारणं वन्दे पन्नकभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवन्ध्यनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचारिकस्नानम् अवोहिष्टामयो भूतानौर्यददातना महेरणाय चक्षुदयो वशिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मादरङ्गमामवो यस्य क्षयाय जिन्वध आपो जनयथा च नः उपचारिकस्नानं समर्पयामि शुद्धोदकस्नानं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वता वृत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्छुभव्यं तदामृतत्वस्येषानः यदन्नेनातिरोहते एतावानस्य महिमातो जायागुंश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोऽर्थवदेत् पुरुषः पादोऽस्यः भवात् पुनः तथा विश्वं विक्रामतो शासनानशने अभि तस्माद् विराट जायता विराजोऽधिपुरुषः स जातो अतिरिच्यता पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इत्मशरद्धभिः सप्तास्यासन् परिधयः त्रिसप्तसमिधकृताः देवा यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवा यजन्त साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः संभृतं वृषदाज्यं पशोगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः रजस्सामानि जघ्निरे छन्दागुंसि जघ्निरे तस्मात् यजुस्तस्मात् जायत तस्मादश्वा अजायन्त एके च भयादतः गावो जघ्निरे तस्मात् जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य को बाहु कावूरो पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः उरो तदस्य द्वैष्यः तद्भागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागं कल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यथास्ते धाता प्रस्ताद्यमुता जहार शक्रः प्रविद्वान् प्रदिचस्रतस्रः तमेवं विद्वान् अमृतैः भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः संभूतपृथिव्यैरसाश्च विश्वकर्मणः समवर्तदाधि तस्य त्वष्टा विदधद्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात्
तमेवं विद्वान् अमृतैः भवति नान्यपन्था व्यतेजनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्म्यं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनुष्याना अमुं मनुष्याना सर्वं मनुष्याना ॐ शान्ति शान्ति शान्तिः ॐ तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नोऽस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः गोत्रोद्भवस्याः नामधेयस्याः श्रीलतानामधेयवत्याः अरविन्दनामधेयस्याः वायुषानक्षत्रे जातस्याः सौन्दर्यानामधेयवत्याः वही नक्षत्रे जातस्याः वैष्णवे नामधेयवत्याः शतभिषानक्षत्रे जातस्याः सह कुटुम्बानाम् गौतम प्रकाश नामधेयस्याः शिवगोत्रोद्भवस्याः धर्मपत्नी मंगला नामधेयवत्याः सपुत्रकाः निश्चिन्त नामधेयस्याः नमन नामधेयस्याः सह कुटुम्बानां क्षेमस्थैर्यधैर्यविजयभयारारोग्यैश्वर्य अभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थं यथाशक्त्यर्चनपूजां करिष्ये ओम श्री वेंकटेशाय नमः ओम श्री श्रीनिवासाय नमः ओम लक्ष्मीपतये नमः ओम अनामयाय नमः ओम अमृतांशाय नमः ओम जगद्वन्द्याय नमः ओम गोविन्दाय नमः ओम शाश्वताय नमः ओम प्रभवे नमः ओम शेषाद्रिनिलयाय नमः ओम देवाय नमः ओम केशवाय नमः ओम मधुसूदनाय नमः ओम अमृताय नमः ओम माधवाय नमः ओम कृष्णाय नमः ओम श्रीहरये नमः ओम माधवाय नमः ओम ज्ञानवञ्जनाय नमः ओम श्रीवत्सवक्षसे नमः ओम सर्वेशाय नमः ओम गोपालाय नमः ओम पुरुषोत्तमाय नमः ओम गोपीश्वराय नमः ओम परस्मै ज्योतिषाय नमः ओम वैकुण्ठपतये नमः ओम अव्ययाय नमः ओम सुधातनवे नमः
ओम यादवेन्द्राय नमः ओम नित्ययौवनरूपवते नमः ओम चतुर्वेदात्मकाय नमः ओम विष्णवे नमः ओम अच्युताय नमः ओम पद्मिने प्रियाय नमः ओम धरापतये नमः ओम सुरपतये नमः ओम निर्मलाय नमः ओम देवपूजिताय नमः ओम चतुर्भुजाय नमः ओम चक्रधराय नमः ओम त्रिधाम्ने नमः ओम त्रिगुणाश्रयाय नमः ओम निर्विकल्पाय नमः ओम निष्कलङ्काय नमः ओम निरान्तकाय नमः ओम निरञ्जनाय नमः ओम निराभासाय नमः ओम नित्यतृप्ताय नमः ओम निर्गुणाय नमः ओम निरुपद्रवाय नमः ओम गदाधराय नमः ओम शारङ्गपाणये नमः ओम नन्दकिने नमः ओम चक्रधारकाय नमः ओम अनेकमूर्तये नमः ओम अव्यक्ताय नमः ओम कटिहस्ताय नमः ओम वरप्रदाय नमः ओम अनेकात्मने नमः ओम दीनबन्धवे नमः ओम अर्थलोकाभयप्रदाय नमः ओम आकाशराजवरदाय नमः ओम योगिहृत्पद्ममन्दिराय नमः ओम दामोदराय नमः ओम जगत्पालाय नमः ओम पापघ्नाय नमः ओम भक्तवत्सलाय नमः ओम त्रिविक्रमाय नमः ओम शिंशुमाराय नमः ओम जटामकुटशोभिताय नमः ओम किङ्किण्याढ्यकरण्डकाय नमः ओम नीलमेघश्यामदर्पे नमः ओम बिल्वपत्रार्चनप्रियाय नमः ओम जगद्व्यापिने नमः ओम जगत्कर्त्रे नमः ओम जगत्साक्षिणे नमः ओम जगत्पतये नमः ओम चिन्तितार्थप्रदाय नमः ओम जिष्णवे नमः ओम दासार्हाय नमः ओम दशरूपवते नमः ओम देवकीनन्दनाय नमः ओम शौरये नमः ओम हयग्रीवाय नमः ओम जनार्दनाय नमः ओम कन्याश्रवणतारेज्याय नमः ओम पीताम्बरधराय नमः ओम अनघाय नमः ओम वनमालिने नमः ओम पद्मनाभाय नमः ओम मृगयासक्तमानसाय नमः ओम अश्वारूढाय नमः ओम खड्गधारिणे नमः ओम धनार्जनसमुत्सुकाय नमः ओम घनसारलसन्मध्यकस्तूरितिलकोज्ज्वलाय नमः ओम सच्चिदानन्दरूपाय नमः ओम जगन्मङ्गलदायकाय नमः ओम यज्ञरूपाय नमः ओम यज्ञभोक्त्रे नमः ओम चिन्मयाय नमः ओम परमेश्वराय नमः ओम परमार्थप्रदायकाय नमः ओम शान्ताय नमः ओम श्रीमते नमः ओम दुर्दण्डविक्रमाय नमः ओम परात्पराय नमः ओम परस्मै ब्रह्मणे नमः ओम श्री विभवे नमः ओम जगदीश्वराय नमः ओम श्री अलबेलमंगापद्मावती समेत वेंकटेश्वर स्वामिने नमो नमः नानाविध परिमलपत्रपुष्पार्चनां समर्पयामि। ओम प्राणाय स्वाहा ओम उपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा। मंगलनाथ वेंकटेश्वर स्वामिनः श्री भगवान वेंकटेश्वर स्वामिनः श्री रमासहस्रनारायण मध्ये मध्ये समर्पयामि हस्तप्रक्षालनं समर्पयामि पादप्रक्षालनं समर्पयामि करोडवस्त्रं समर्पयामि। ओम हिरण्यपात्रं वदापोर्णं ददाते मतव्यवसानेते एकदा ब्रह्मणोपहरते एकदैव यजमानायुस्तेजो ददाति। सम्राजं च विराजं च अभिषेर्यातनो गृहे लक्ष्मीराष्ट्रस्य यामुखे तयामासकं सृजामसि मानोऽहिगुंसेर्जातवेदो गामष्टं पुरुषं जगत् अभिभ्रदघ्नाय हि प्रियामा परिपातया। श्री अलवेलमंगापद्मावती समेत वेंकटेश्वर स्वामिनः श्री भवानी शंकर स्वामिनः कर्पूरदिव्यमङ्गलनीराजनदीपं सन्दर्शयामि। नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि नमस्करोमि।
नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् इति मन्त्रपुष्पाञ्जलिं समर्पयामि। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो। नमस्कारान् समर्पयामि। अनेन कृता यथाशक्ति पूजनेन भगवन्तरात्मकः सर्वं श्रीपरमेश्वरार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय इति समर्पयामि। Somebody wants Telugu? Kannada, right? Telugu? English? ఇంకోటి ఉంది తెలుగు తెలుగు అలా One year I know, 1 year I did it. Put it in first time. यथाशक्ति विष्णु सहस्रनाम पारायणं करिष्ये। ओम श्रीमते रामानुजाय नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासवसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकदातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ओम नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरो उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवा शुभम्।
को धर्मः सर्वधर्माणां भवतः परमो मतः किं च पन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भुवनानां योगिनः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रशासनस्य जगन्नाथस्य भूपदे विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप्तः देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनसृष्टेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खबृहन्नन्दके चक्रेति कीलकम् शार्ङ्गदन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणिविलसत्सैकतैर्मौक्तिकानां मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः पादौ यस्य नाभिर्वियदसुरनिलच्छन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरकटको भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहस्रवक्षस्थलशोभितोस्तुवं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायदाक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च
योगो योगविदाम्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः शर्वः शर्वः शिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महात्मनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्वष्टास्तमिष्टस्तविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रभूदस्त्रिकगुप्तां पवित्रं मङ्गलं परम् ईशान प्राणत प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजापवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः विशाखविरमेयात्मा सर्वयोगविनिस्मृतः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः क्षुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थानुर्वरारोहो महातमाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्रविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्टश्चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघो शिरूर्जितः अदीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अदीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधीर् महेश्वासो मणिभक्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विशुदात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषश्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणीर्श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको बन्धिरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभुर्विभुः सत्कर्ता सत्कृतः साधुर्जघ्नुर्नारायणो नरः अशङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्विषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः स्थितिविष्टप्रकाशनः ओजस्तेजो द्विविधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः सशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टः सृष्टेष्टः शिखण्डीनभुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितः प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमर्दः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलश्चतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरकृत् महर्दिरुद्धो रुद्रात्मा महाक्षो गरुडध्वजः
अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो मेघवानपिताशनः उद्भवक्षो मनो देवः श्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानो ध्रुवः परर्दिक् परमस्पष्टः तुष्टः पुष्टः सुवेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुप्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेद्यश्च कृतः सप्तं सतां गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुगतः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वपशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसदक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गवस्तिने निस्सत्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्गोप्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्दात्मा महोदतिशयोऽन्तरः अजो महाकस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिससाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्माङ्गो जितकृष्णो दृढः शङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः क्षुदत्वा कण्ठपरशुर्दारुणो द्रविणप्रतः दिवस्त्रिक्सर्पदृग्व्यासो व्याचस्पतिरयो निजः सामगः सामनिर्वाणं भेषजं विशक संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिरस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवत्सा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्पङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रप्रतिहतः प्रद्युम्नो मितविक्रमः कालनेमिनिहासौरिशूरशौरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतात्मः अनिर्देश्य वपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्ञा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतस्तोत्रारणप्रियः पूर्णः पूर्णयिता पुण्यः पुण्यकीर्तिरणामयः
तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सत्कृतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यजुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो अतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः सवक्कः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गती वीरः विषमः शून्यो हृदाशीरचलश्चलः अमानीमानतो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजोदन्यः सत्यमेधादरादरः तेजो वृषोद्युदितरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारङ्गस्तुदन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजजनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाकृतो महाकर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यः पावनो नलः अमृताशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजित् शत्रुतापनः न्यक्रोधो उदुम्बरो स्वस्तच्चानूरार्धनिषूदनः सहस्राक्षिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनको चिन्त्यो भयकृद्भयनाशनः अनुर्बृहदृशस्थूलो गुणबृह्निर्गुणो महान् अधृतस्वसृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृद्गदितो योगी योगीशः सर्वकामदः आश्रमश्चमनः श्यामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विहाय सकतिर्ज्योतिर्सुरुचिरुदवुः विभुः रविर्विरोचनः सूर्यः सविता रविरोचनः अनन्तो बुधभोक्ता सुगतो नैकतोऽग्रजः अनिर्विन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्तिदक्षिणः अरौद्रकुण्डली चक्री विक्रम्यूजितशासनः शब्दाधिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः शनिनाम्बरः विद्वत्तमोदीतभयः पुण्यश्रवणकीर्तनः उत्कुटारुणो दुष्कृतिः पुण्यो दुष्प्रणाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गतः जननो जनजन्मातिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणतिर्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिकः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञाङ्गहृद्यज्ञगुह्यमन्नमन्नादलेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा चितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री शार्ङ्गजम्बागदाधरः गताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति प्रणमालीगदीशार्गी शङ्खे चक्रे च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु
वनमाले गदीशार्ङ्गी शङ्खे चक्रे च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाले गदीशार्ङ्गी शङ्खे चक्रे च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु इति तं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् एकं शृणुयात् नित्यं निश्चाभिपरिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो जनसमृद्धस्य शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमवाप्नुयात् कामानवाप्नुयात् कामे प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान्यः सदोत्थाय चुतिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं यादि प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगात्तो मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान्यतितरस्याशु पुरुषः पुरुषोत्तमम् स्तुमन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमदेया न श्रद्धा भक्ति समन्वितः उज्जेतात्मसुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः न्यक्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौस्तचन्द्रार्कनक्षत्राकन्दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसम् जगद्वशे वर्तते तं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिस्तत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रथमो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा शाङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुकव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्करं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मभद्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयो नमः व्यास उवाच वासनाद् वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुत ॐ नमः इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमोऽस्तु अनन्ताय सकल
सहस्रमूर्तये सहस्रपादाक्षि शिरोरुवाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिप्रकारिणे नमः सहस्रकोटिप्रकारिणे नमो नमः इति संजय उवाच यत्र योगेश्वर कृष्णो यत्र वार्तो तनुत्तरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ताविषण्णाश्चिलाश्च पीता घोरेषु शव्यादिषु वर्तमानाः संकीर्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अभिप्रदघ्नागहि प्रियामा परिपातया